अथ 50 सर्गः। तम् शब्दमवसुप्तस्तु जटायुरथ शुश्रुवे निरैक्षद्रावणम् क्षिप्रम् वैदेहीम् च ददर्शसः। ततः पर्वतशृङ्गाभस्तीक्ष्णतुण्डः खगोत्तमः वनस्पतिगतः श्रीमान् व्याजहारशुभाम् गिरम्। दशग्रीवस्थितो धर्मे पुराणे सत्यसंश्रयः। भ्रातस्त्वम् निन्दितम् कर्म कर्तुम् नार्हसि साम्प्रतम्। जटायुर्नाम नाम्नाहम् गृध्रराजो महाबलः राजा सर्वस्य लोकस्य महेन्द्रवरुणोपमः। लोकानाम् च हिते युक्तो रामो दशरथात्मजः। तस्यैषा लोकनाथस्य धर्मपत्नी यशस्विनी। सीता नाम वरारोहायाम् त्वम् हर्तुमिहेच्छसि। कथम् राजा स्थितो धर्मे परदारान् परामृशेत्। रक्षणीया विशेषेण राजदारा महाबला। निवर्तय गतिम् नीचाम् परदाराभिमर्शनात्। न तत्समाचरेद्धीरो यत्परोऽस्य विगर्हयेत्। यथात्मनस्तथान्येषाम् दारारक्ष्या विमर्शनात्। अर्थम् वा यदि वा कामम् शिष्टाः शास्त्रेष्वनागतम्। व्यवस्यन्त्यनुराजानम् धर्मम् पौलस्त्यनन्दना। राजा धर्मश्च कामश्च द्रव्याणाम् चोत्तमो निधिः। धर्मः शुभम् वा पापम् वा राजमूलम् प्रवर्तते। पापस्वभावश्च फलः कथम् त्वम् रक्षसाम्बरा। ऐश्वर्यमपि सम्प्राप्तो विमानमिव दुष्कृती। कामस्वभावो यस्योऽसौ न शक्यस्तम् प्रमार्जितुम्। न हि दुष्टात्मनामार्यमावसत्यालये चिरम्। विषये वा पुरे वा ते यदा रामो महाबलः। नापराध्यति धर्मात्मा कथम् तस्यापराध्यसि। यदि शूर्पणखा हेतोर्जनस्थानगतः खरः। अतिवृत्तो हतः पूर्वम् रामेणाक्लिष्टकर्मणा। अत्र ब्रूहि यथा तत्त्वम् को रामस्य व्यतिक्रमः। यस्य त्वम् लोकनाथस्य हृत्वा भार्याम् गमिष्यसि। क्षिप्रम् विसृज वैदेहीम् मात्वा घोरेण चक्षुषा। दहेद्दहनभूतेन वृत्रमिन्द्राशनिर्यथा। सर्पमाशीविषम् बद्ध्वा वस्त्रान् तेनावबुध्यसे। ग्रीवायाम् प्रतिमुक्तम् च कालपाशम् न पश्यसि। सभारः सौम्य भर्तव्यो यो नरम् नावसादयेत्। तदन्नमपि भोक्तव्यम् जीर्यते यदनामयम्। यत्कृत्वा न भवेद्धर्मो न कीर्तिर्न यशो ध्रुवम्। शरीरस्य भवेत् खेदः कस्तत्कर्म समाचरेत्। 60 वर्षसहस्राणि जातस्य मम रावण। पितृपैतामहम् राज्यम् यथा वदनुतिष्ठतः। वृद्धोऽहम् त्वम् युवाधन्वी सरथः कवचीशरी। न चाप्यादाय कुशली वैदेहीम् मे गमिष्यसि। न शक्तस्त्वम् बलाद्धर्तुम् वैदेहीम् मम पश्यतः। हेतुभिर्न्यायसंयुक्तैर्ध्रुवाम् वेदश्रुतीमिव। युध्यस्व यदि शूरोऽसि मुहूर्तम् तिष्ठ रावण। शयिष्यसे हतो भूमौ यथा पूर्वम् खरस्तथा। असकृत्संयुगे येन निहता दैत्यदानवाः। न चिराच्चिरवासास्त्वाम् रामो युधि वधिष्यति। किन्नु शक्यम् मया कर्तुम् गतौ दूरम् नृपात्मजौ। क्षिप्रम् त्वम् नश्यसे नीचतयोर्भीतो न संशयः। न हि मे जीवमानस्य नयिष्यसि शुभामिमाम्। सीताम् कमलपत्राक्षीम् रामस्य महिषीम् प्रियाम्। अवश्यम् तु मया कार्यम् प्रियम् तस्य महात्मनः। जीवितेनापि रामस्य तथा दशरथस्य च। तिष्ठ तिष्ठ दशग्रीवमुहूर्तम् पश्य रावण। वृन्तादिव फलम् त्वाम् तु पातयेयम् रथोत्तमात्। युद्धातिथ्यम् प्रदास्यामि यथा प्राणम् निशाचर। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये
अरण्यकाण्डे 50 सर्गः।